अथ तृतीयोऽध्यायः। उद्धव उवाच ततः स आगत्य पुरं स्वपित्रोः चिकीर्षयाशं बलदेव संयुतः निपात्य तुङ्गाद्रिपुयूतनादं हतं व्यकर्षत् व्यसुमोजसोर्व्यां सान्दीपने सकृत्प्रोक्तं ब्रह्माधीत्य सविस्तरम् तस्मै प्रादाद्वरं पुत्रं मृतं पञ्चजनोदराद् समाहुता भीष्मककन्यया ये श्रियस्सवर्णेन बुभूषयैषां गान्धर्ववृत्त्या मिषतां स्वभागं जह्रे पदं मूर्ध्नि ददत् सुपर्णः ककुद्मतो विद्धनसोदमित्वा स्वयंवरे नाग्नजितीमुवाह तद्भग्नमानानपि गृध्यतोऽज्ञान् जग्ने क्षतः शस्त्रभृतः स्वशस्त्रैः प्रियं प्रभुर्ग्राम्य इव प्रियाया विधित्सुरार्चत् द्युतरुं यदर्थे वज्र्याद्रवत्तं सगणोरुषान्तः क्रीडामृगो नूनमयं वधूनां सुतं वृधे कं वपुषाग्रसन्तं दृष्ट्वा सुनाभोन्मतितं धरित्र्या आमन्त्रितस्तत्तनयाय शेषं दत्त्वा तदन्तःपुरम् आविवेश तत्राहृतास्ता नरदेवकन्याः कुजेन दृष्ट्वा हरिम् आर्तबन्धुम् उत्थाय सद्यो जगृहुः प्रहर्ष व्रीडानुरागप्रहितावलोकैः आसां मुहूर्त एकस्मिन् नानागारेषु योषितां सविदं जगृहे पाणीन् अनुरूपस्वमायया तासु अपत्यानि अजनयत् आत्मतुल्यानि सर्वतः एकैकस्यां दश दश प्रकृतेर्विबुभूषया कालमाघदशाल्वादीन् अनीकैरुन्दतः पुरम् अजीघनत् स्वयं दिव्यं स्वपुंसां तेजादिशत् शम्बरं द्विविधं बाणं मुरं बल्वलमेव च अन्यांश दन्तवक्त्रादीन् अवधीत्कांश्च घातयत् अथ ते भ्रातृपुत्राणां पक्षयोः पतितान् नृपान् चचालभूः कुरुक्षेत्रं येषाम् आपततां बलैः सकर्णदुःशासनसौबलानां कुमन्त्रपाकेन हतश्रियायुषम् सुयोधनं सानुचरं शयानं भग्नोरुमुर्व्यां नननन्द पश्यन् कियान् भुवोऽयं क्षपितोरुभारो यद्रोणभीष्मार्जुन भीममूलैः अष्टादशाक्षौ हिडिको मदंशैः आस्ते बलं दुर्विषहं यदूनां मितो यदैषां भविता विवादो मध्वामदाताम्रविलोचनानां नैषां वधोपाय इयान् अतोऽन्यो मय्युध्यतेऽन्तर्ददते स्वयं स्म एवं सञ्चिन्त्य भगवान् स्वराज्ये स्थाप्य धर्मजं नन्दयामास सुहृदः साधूनां वर्त्म उत्तरायां धृतः पूरोः वंशः साध्वभिमन्युना स वै द्रौण्यस्त्रसञ्चिन्नः पुनर्भगवता धृतः अयाजयद्धर्मसुतम् अश्वमेधैस्त्रिभिर्विभुः सोऽपिक्ष्मामनुजैरक्षन् रेमे कृष्णम् अनुव्रतः भगवानपि विश्वात्मा लोकवेदपथानुगः कामान् सिषेवे द्वार्वत्याम् असक्तः साङ्ख्यमास्तितः स्निग्धस्मितावलोकेन वाचा पीयूषकल्पया चरित्रेणानवद्येन श्रीनिकेतेन चात्मना इमं लोकं ममुं चैव रमयन् सुतरां यदून्
रेमे क्षणदया दत्तक्षणस्त्रीक्षणसौहृदः तस्यैवं रममाणस्य संवत्सरगणान् बहून् गृहमेधेषु योगेषु विरागः समजायत तैवाधीनेषु कामेषु दैवाधीनस्वयं पुमान् को विस्रम्भेत योगेन योगेश्वरम् अनुव्रतः पुर्यां कदाचित् क्रीडद्भिः यदुभोजकुमारकैः कोपिता मुनयः शेपुः भगवन्मतकोविदाः ततः कतिपयैर्मासैः वृष्णिभोजान्तकादयः ययुः प्रभासं संहृष्टा रतैर्देवविमोहिताः तत्र स्नात्वा पितृन्देवान् ऋषींश्चैव तदम्भसा तर्पयित्वा तविप्रेभ्यो गावो बहुगुणा ददुः हिरण्यं रजतं शय्यां वासांसि अजिनकम्बलान् यानं रथान् इभान् कन्या धरां वृत्तिकरीमपि अन्नं चोरुरसं तेभ्यो दत्त्वा भगवदर्पणम् गोविप्रार्तासवः शूराः प्रणेमुः भुवि मूर्धभिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे तृतीयोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।